ప్రియవ్రతశ్చ ప్రియపుత్రభూతా రాజ్ఞేధ్వరాజాదుదితో हि नाभिः त्वां दृष्ट्वा निष्ठदमिष्टिमध्ये तवैव दृष्ट्यै कृतयज्ञकर्म अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाबर्हिषि विश्वमूर्ते नाभिप्रियायामथमेरुदेव्यां त्वमंशतो भूर्षभाविदानः आलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोके भृतिराज्यभारं निधाय सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेव्ये गतशीलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्नजनाभवर्षे यदा तदा त्वं नियोगशक्त्या स्ववर्षमेनद्गदधा सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजेजनत्तत्तशतं तनूजान् येषां क्षितीशोभदग्रजन्मा नवाभवन् योगिवरा नवान्ये स्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद्भूसुरभूयवीयुः त्वासुतेभ्योतमुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंसवृत्तिम् अधाजरोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वविरहस्यमानः विकारहीनो विचचार कृष्णां महीमहीनात्मरसाभिलीनः शयोव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं तवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुर्वातनाथ